ॐ भद्रं कर्णे विश्रुणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंशस्तनूभिः विशेम देवहितं यथायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्च्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु आपमापामपश्शर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सकसञ्च स्करद्रिया वायुवश्वारश्मिपतयः मरीच्यात्मानो अद्रुगः देवीर्भुवनसूवरीः पुत्रवत्त्वाय मे सुता महानाम्नेर्महामानाः महसो महसस्वः देवी पर्जन्यसूवरीः पुत्रवत्त्वाय मे सुताम् अपाश्नुष्णिमपारक्षः अपाश्न्युष्णिमपारगम् अपाग्रामपचावर्तिम् अपधेवीरितोहिताम् वज्रं देवीरजीताग्श्च भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीषतां शिवा नश्यन्तमा भवन्तो दिव्या आप ओषधयः सुमृडीका सरस्वती मा ते व्योमसन्दृशी स्मृतिप्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विधास्यते सूर्यो मरीचिमा धत्ते सर्वस्माद्भुवनदधि तस्याः पाकविशेषेण स्मृतं कालविशेषणम् नदीव प्रभवात् काचित् अक्षय्यास्यन्दते यथा तान्नद्योऽभिशमायन्ति सोरुस्सती न निवर्तते एवन्नानासमुत्थानाः कालाः संवत्सरग्सृताः अणुषश्च महषश्च सर्वे समभयन्त्रितं सतैः सर्वैः समाविष्टः ऊरुः सन्न निवर्तते अधिसंवत्सरं विद्यात् तथैव लक्षणे अणुभिश्च महद्भिश्च समारूढप्रदृश्यते संवत्सरप्रत्यक्षेण नादिसत्त्वप्रदृश्यते पठरो विक्लितः पिङ्गः एतद्वरुणलक्षणं यत्रैतदुपदृश्यते सहस्रं तत्र नीयते एकगिंहि शिरोर्नानामुखे कृत्स्नं तदृदुलक्षणं उभयदः सत्तेन्द्रियाणि जल्पितं त्वेव दिह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रं ते अन्यत्यजतं ते अन्यत् विषुरूपे अहनेद्यौरिवासि विश्वाहि माया अवसिस्वदावः भद्राते पूषन्निगरातिरस्विति नात्र भुवनं न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यात्
Yetadvai samvatsarasya priyatamagum rupam Yosya mahanartha utpatsya mano bhavati Idam punyam kurushveti tamaharanam dadhyate Sakanjanagum saptatamagure kajam Shadudyamardayo devajayiti Tesha mittani vikitani dhamasaham Statre rejante vikritani rupasaham Konu madhya amititaham Sakha sakhayam abravite Jahako asmadhijate Yastityajasakivitagum sakhayam Natasya vachya bhago asti Yadi gum shrinot yalaka gum shrinoti Nahi praveda sukurtas yapantha miti Rutur rutuna nudhyamanaham Vinanada bidavaham Shastis chatrakum shaka valgagam Shukla krishno sachastiko Sara gavastrair jaradakshaham Vasanto vasubhissaham Samvatsarasya savituh Praishakrit pratama smritaham Amuna dayadetyanyana Amugishchapari rachataham Yeta vacha prayujyante Yatraitadupadrishyate Yeta deva vijaniyat Pramanam kalaparyaye Visheshanantu vakshyamaham Ritunam tannibhodatam Shuklavasa rudraganaham Grishmena vartate saham Nijagan prativigum sarvam Jyotisha pradikena saham Vishwarupani vasagumsi Adityanam nibodata Samvatsarinam karmaphalam Varsha birdadata gumsaham Adukko dukkha chakshuriva Tadmapitai vadrishyate Sitena avyatayanniva Rurudakshai vadrishyate Klatayate jalatascheiva Samyatascasya chakshushi Yavai praja braggasyante Samvatsarakta braggasyante Yapratitishtanti Samvatsareta pratitishtanti Varshabhyayityartha